केरलम देवभूमि ही गोडसाउंड कंट्री इति विश्वे प्रसिद्धम भारतस्य दक्षिणे भागे विराजते परशुरामः परशुना निर्मित इति इतिहास प्रमाणभूतं स्थानमिदं जगद्गुरु शंकराचार्यस्य अवतारेण पुण्यभूमि ही केरलस्य सांस्कृतिक राजधानी भवति त्रिशूर मंदिरेषु केरलीय शैल्या प्रचाल्यमानः उत्सवः पूरम इति कथ्यते जगद्गुरोः शंकराचार्यस्य जन्मकारणीभूते वटक्कुन्नाथन मंदिर प्रांगणे जायमानः त्रिशूरपूरम इत्युत्सवः समग्रेपि विश्वे प्रख्यातः वर्तते अस्मिन् केरलराज्ये केंद्रीय संस्कृत विश्वविद्यालयस्य गुरुवायूर परिसरः त्रिशूर जनपदे संप्रवर्तते शताधिक वर्षेभ्यः संस्कृतस्य अध्ययन अध्यापन शास्त्र संरक्षणादिषु केरले लब्ध प्रतिष्ठः वर्तते अयं गुरुवायूर परिसरः The campus took its historical journey, the long-cherished dream of Sri P.T. Kuriakose Master for teaching Sanskrit began in 1909, named as Sahitya Deepika Sanskrit Vidyapita. The Sahitya Deepika Sanskrit Vidyapita was taken over by Rashtriya Sanskrit Sansthan on 16 July 1979. The university was raised to the status of Central Sanskrit University. The present Vice Chancellor, Professor Srinivasa Varkedi, is an erudite scholar who is multifaceted and dedicated to academic excellence. Our director, Professor Lalit Kumar Sahu, stands testament to the progress of the institution. Guruvayur Parishare Vidyamanaha Panchasatadhika Chhatraha Chhatrascha Swasva Karmasu Naipunyam Pradarshayanti Kincha Atratyaha Sarve Adhyapakaha Adhyapikascha Vidvansaha Santi Vidusyascha Vidyante. We are extending our help to all students and for their welfare of the institution we are working. According to the record, this campus is going to be completed 30 years at Purnatagra. I am Jansi Sir from Wayanad district, Kerala. My son Alan Giosoy is studying Central Sanskrit University of Thrissur. They are getting good opportunities in sports, games, arts, etc. I am very proud to say that my son Alan Giosoy got good chance to participate national level drama competition at Puri, Odisha. They are getting innovative other curricular activities in campus wise. So they are very happy to be there in the campus and also in the foster. The authorities are giving awareness classes and also giving good consideration. Really, I am very proud of my son, his friends, his teachers, and the campus in Guruvayur campus. Thank you. Thank you very much. Shatadhika Varshebhyah Samskritasya Adhyayana Adhyapana Shastra Samrakshanadishu Kerale Labdha Pratishtaha Vartate Ayam Guruvayur Parisaraha Etadartham Naike Vidya Shakhaha Atravartante Sahitya Vidya Shakha
त्रिसप्तत्युत्तर नवशताधिक एकसहस्रतमे वर्षे अस्य परिसरस्य मूलस्थाने पावर्टी ग्रामे समारब्धा विद्याशाखा भवति साहित्यविद्याशाखा। छन्दशास्त्रीयाणाम् अलङ्कारादीनां च विषयाणां शास्त्रीयरीत्या पाठनाय अधुना पञ्च आचार्याः अस्मिन् विभागे सन्ति। व्याकरणविद्याशाखा पावर्टी मध्ये स्वर्गीयेन पीटी कुरियाकोस् महाशयेन प्रारब्धे साहित्यदीपिका संस्कृतविद्यापीठे त्रिसप्तत्युत्तरनवशताधिकएकसहस्रतमे वर्षे व्याकरणविद्याशाखा प्रारब्धा। सद्यः अस्यां विद्याशाखायां सर्वशास्त्रोपकारकस्य व्याकरणस्य पाठनाय शब्दशास्त्रमर्मज्ञाः चत्वारः आचार्याः सन्ति। वेदान्तविद्याशाखा साहित्यविद्याशाखया तथा व्याकरणविद्याशाखया च साकं विद्याशाखानां समारम्भकाले एव पावर्टी मध्ये समारब्धा विद्याशाखा भवति वेदान्तविद्याशाखा। जगद्गुरोः आदिशङ्कराचार्यस्य अवतारभूमौ अद्वैततत्त्वं यथायथं व्याख्यातुं सिद्धाः आचार्याः चत्वारः विद्याशाखायाम् अस्यां वर्तन्ते अधुना। द्विसहस्रतमवर्षात् न्यायविद्याशाखा परिसरेऽस्मिन् सम्प्रवर्तते। नव्यन्यायपरम्परायाः शास्त्रीयं शिक्षणं विदधातुं न्यायशास्त्रसूरिणः त्रयः आचार्याः विद्यन्ते। शिक्षाशास्त्रविद्याशाखा उपपञ्चाशत् वर्षेभ्यः कुशलानां संस्कृताध्यापकानां निर्माणे निरता भवति इयं विद्याशाखा। छात्राध्यापकानां पाठनाय अत्र अष्टौ आचार्याः सन्ति। ज्योतिषविद्याशाखा नवोत्तरद्विसहस्रतमे वर्षे ज्योतिषशास्त्रविद्याशाखा अस्मिन् परिसरे समारब्धा। ज्योतिषशास्त्रे केरलीयज्योतिषस्य महत् योगदानं निर्वोढुं विद्याशाखायाम् अस्यां चत्वारः आचार्याः सन्ति। नूतनतया समारब्धासु विद्याशाखासु अन्यतमा वर्तते आङ्ग्लविद्याशाखा। आङ्ग्लस्य पाठनं बहुवर्षेभ्यः प्रचलदस्ति। संस्कृतच्छात्राणाम् आङ्ग्लाभिरुचिसंवर्धनाय आचार्यद्वयमत्र वर्तते। भारतीयभाषाविद्याशाखा केरलभाषां मलयाळं पाठयितुम् एका सहायकाचार्या तथा हिन्दीभाषां पाठयितुम् एका अतिथि अध्यापिका च वर्तेते। सामाजिकविज्ञानविद्याशाखा अस्यां विद्याशाखायाम् इतिहासं पाठयितुम् एका अतिथि अध्यापिका वर्तते। सङ्गणकविज्ञानप्राकृतिकभाषाप्रसंस्करणविद्याशाखा अस्यां विद्याशाखायां द्वे अतिथि अध्यापिके सङ्गणकविज्ञानं प्रदातुं समुपस्थिते। यौगिकविज्ञान अध्यात्मविद्याशाखा तथा आयुर्वेदप्राकृतिकचिकित्साविद्याशाखा च परिसरे वर्तते। उभयत्रापि एकैकः संविदाध्यापकः वर्तते। पावर्टी परिसरः तत्र मुक्तस्वाध्यायपीठस्य पाठ्यक्रमः निरन्तरं प्रचलति। एवमेव विभिन्न प्रमाणपत्राणां पाठ्यक्रमाः अपि तत्र वर्तन्ते। छात्राणां सम्यक् पठनाय विभिन्नानि भौतिकसाधनानि उपलभ्यन्ते।
अहम मम्यालक्ष्मी केंद्रीय संस्कृत विश्वविद्यालयस्य गुरुवायूर परिसरे वेदांत विभागे प्रथम वर्षीय आचार्य छात्रा अस्मि। अत्र संस्कृत भाषायामेव पाठनं कुर्वन्ति, शास्त्र विषयाः सम्यक् रीत्या पाठयन्ति, अस्माभिः सह आचार्याः संस्कृतेनैव वाचनं कुर्वन्ति, वयमपि तथा एव। उद्योगप्राप्त्यर्थं नेट्, केटेट्, सेट् इत्यादि परीक्षार्थं विशेषकक्ष्याः वर्तन्ते। छात्राणां कल्याणाय सर्वेभ्यः छात्रेभ्यः छात्रवृत्तिः दीयते। परिसरे विद्युत संरक्षणाय विभिन्नाः उपक्रमाः क्रियमाणाः सन्ति। तत्र विद्युत संरक्षणाय परिसरीय भवनेषु अत्यल्प विद्युतः विनियोगाय एलईडी दीपाः, बीएलडीसी व्यजनानि च संस्थापितानि वर्तन्ते। एवमेव विद्युतः अनुपयोगे सति पिञ्जानां पिधानव्यवस्था छात्राणां कृते सूचिता वर्तते। छात्राणां शारीरिकक्षमतावर्धनाय, कायिकाभिरुचेः प्रचोदनाय च शारीरिकशिक्षानिदेशकः परिसरे सर्वदा सिद्धोऽस्ति। परिसरे विद्यमानानां सर्वेषामपि स्वास्थ्यसंरक्षणार्थम् आयुर्वेदवैद्यस्य सेवा रात्रावपि समुपलभ्यते। परिसरीयाणां मानसिकशारीरिक आध्यात्मिकोन्नत्यै आसनप्राणायामादिकं पाठयितुं योगाध्यापकस्य सदुपयोगः योगसदने क्रियते। समाजस्य उपयोगाय परिसरेण बहुविधकार्यक्रमाः समाज उपयोगितायै क्रियन्ते। गुरुवायूरुपरिसरः उच्चशिक्षाक्षेत्रे संस्कृतशिक्षायाः प्रचारे प्रसारे च शास्त्रसंरक्षणपरम्परायां च निरन्तरं स्वीयं योगदानं प्रददाति। सेंट्रल यूनिवर्सिटी एंट्रेंस टेस्ट इति आरब्धं वर्तते। तत्र शास्त्री कक्षायाः शिक्षाशास्त्री कक्षायाश्च ऑनलाइन प्रवेशपरीक्षा आरब्धा वर्तते। केरलेषु संस्कृतक्षेत्रे विद्यमानेषु संस्कृताध्यापकेषु अत्यधिकाः अध्यापकाः अस्मात् परिसरात् प्राप्तविद्याः सन्ति। नमस्ते, अहम् सिद्धार्थः। अत्र
षड्वर्षेभ्यः पूर्वं विद्यार्थी आसम्। षड्वर्षेभ्यः पूर्वं अत्र शिक्षाशास्त्रीम् अधीत्य इदानीमेव प्रत्यागच्छन् अस्मि। सुहृदः अपि मया साकम् अत्र आगताः वर्तन्ते। तैः सह एकं मेलनम् इति उद्दिश्य एव अत्र सर्वेषाम् आगमनम्। षड्वर्षेभ्यः पूर्वम् अत्र शिक्षाशास्त्रविभागे संस्कृतमाध्यमेन एव पाठनमासीत्। तत्र संस्कृतवाङ्मये संस्कृत अध्यापकानां मैत्रीभावः, संस्कृत अध्यापकानां संस्कृतचित्तानाम् ऐक्यम् एवं सर्वमासीत्। तत्र संस्कृतम् अधीत्य इदानीं कण्णूर् जनपदे एकस्मिन् उच्चविद्यालये संस्कृत अध्यापकरूपेण कार्यं कुर्वन् अस्मि। अत्र बहवः छात्राः संस्कृतं पठन्ति इति अवगच्छामि। संस्कृतस्य प्रसारणं प्रचारणं च अस्माकं सर्वेषां दायित्वमस्ति इति विचिन्त्य संस्कृतक्षेत्रे उत्तमाः भवन्तु इति प्रार्थये। सादर नमस्कारः। केन्द्रीय संस्कृत विश्वविद्यालयस्य गुरुवायूर् परिसरस्य अत्यन्तं वैशिष्ट्यमस्ति पंडित प्रकाण्डेन कुरियाकू मास्टर् महोदयेन समारब्धत्वात् तेषां अनुग्रहेणैव अस्मिन् परिसरे बहवः पण्डिताः अध्यापकपदम् अलङ्कृताः बहवः छात्राश्च नानाशास्त्रेषु निष्णाताः आसन्। तथा अहमपि अत्रैव अधीत्य अत्रैव अध्यापिका जाता। मम अनुभवे बहवः छात्राः अत्र नानाशास्त्रेषु निष्णाताः अभूत्। NEP 2020 अनुसारं शास्त्री प्रथमवर्षे, आचार्य प्रथमवर्षे, शिक्षाशास्त्र प्रथमवर्षे च मूल्यांकने पाठ्यक्रमे च परिवर्तनम् आनीतं वर्तते। मल्टी एंट्री मल्टी एग्जिट व्यवस्था आरब्धा वर्तते। शिक्षाशास्त्र विद्याशाखायां ITEP इत्यस्याः प्रक्रिया अपि प्रारब्धा वर्तते। शास्त्र परंपरायाः संरक्षणाय वाक्यार्थ प्रशिक्षणं चर्चा प्रश्नोत्तरादि क्रियाः प्रकल्पिताः सन्ति। गुरूणां गुरुः विद्या बन्धुजनो विदेशगमने एवं सुभाषितस्य कंठपाठं वयं प्रतिदिनं कुर्मः। छात्राणां वाक्कौशलवर्धनाय प्रतिबुधवासरं वाग्वर्धिनी सभा संचाल्यते। संस्कृतवातावरणे प्रवर्धमानानां परिसरच्छात्राणां कृते अत्रत्य पाठ्यक्रमाः विविधाः गतिविधयश्च विभिन्नानां उपजीविकानां वातायनानि समुद्घाटयन्ति। Through their outstanding performance, our students have bagged many prizes in various literary, cultural and sports competitions conducted at national level. The campus aims to revive
and revitalize the traditional Shastric Sanskrit knowledge and bring to the modern streams of education with special reference to Kerala's tradition and heritage. Central Sanskrit University Guruvayur campus signifies learning from the past, assimilating the present, and planning for the future. Jayatu Sanskritam, Jayatu Bharatam, Loka Samasta Sukhino Bhavantu, Loka Samasta Sukhino Bhavantu, Loka Samasta Sukhino Bhavantu.